विद्युतिमिन्दु किरीटा तुङ्गकुचां नयनत्रययुक्ता स्मेरमुखीं वरदाङ्कुशपाशाभीतिकराजे भुवनेशे देव्या ह ते तत्र महासुरेन्द्रे सेन्द्रासुरावह्नि पुरोगमास्ता आत्यायनीम् तुष्टुवुरिष्ठलाभात् विकाशिवक्त्राब्ज विकासिताशाः देवि प्रपन्नाति हरे प्रसीद प्रसीद मात जगतोऽखिलस्य प्रसीद विश्वेश्वरि पाहि विश्वम् त्वमीश्वरी देर्विचराचरस्य आधारभूता जगतस्त्वमेका मही यतस्थितासि अपाम् स्वरूपस्थितया त्वयैतत् आप्यायते कृत् स्नमलङ्घ्यवीर्ये त्वम् वैष्णवीशक्तिरनन्तवीर्या विश्वस्य बीजम् परमासि माया सम्मोहितम् देवि समस्तमेतत् म् वै प्रसन्ना भुवि मुक्तिहेतुः विद्या समस्तास्तव देव भेदाः स्त्रियः समस्ता सकला जगत्सु वयैकया पूरितमम् का ते स्तुतिस्तौ व्यपरापरोक्तिः सर्वभूताय नादेवी भुक्तिमुक्तिप्रदायिनी त्वम् स्तुता स्तुतये का वा भवन्तु परमोक्तयः सर्वस्य बुद्धिरूपेण जनस्य हृदि संस्थिते स्वर्गापवर्गदे देवि नारायणि नमोऽस्तु ते कलाकाष्ठादिरूपेण परिणाम प्रदायिनी विश्वस्योपरतौ शक्ते नारायणि नमोऽस्तु ते सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्म्बके गौरि नारायणि नमोऽस्तु ते सृष्टिश्चिति शक्तिभूते सनातनी गुणाश्रये गुणमये नारायणि नमोऽस्तु ते विघटनागतदि